దశకం 15. మతిరిహ గుణసక్త బంధకృత్వేష్వసక్త త్వమృతకృదు పరుంధే భక్తియోగస్తు శక్తిం మహదనుగమలభ్య భక్తిరేవాత్ర సాధ్య కపిలతనురితి త్వం దేవహుత్యేన్యగాది ప్రకృతి మహదహంకారా చ మాత్రా చ భూత న్యపి హృదపి దశాక్షీ పురుష పంచవింశః इति विदित विभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देह्युत्यैन्यगादीः प्रकृतिगत गुणौघैर्नाज्यते पूरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देहहुत्यैन्यगादीः विमलमतिरूप्मुरुपात्यैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः मम गुणगणलीला कर्णनैकीर्तनाद्यैः मैसुरसरिदोघा प्रज्ञचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगादीः अहं बहुलहिंसा सञ्चितार्धै कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगादीः युवतिजठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यैन्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपगामी मयि निहितमकामं कर्म तु दक्पदार्थं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्गैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां परम किमु बहुक्या त्वत्पदाम्बोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं त्वद्विधूया मयान्मे गुरुपवनपुरेश त्वय्युपदात् स्वभक्तिं नारायण अखिल गुरो भगवन् नमस्ते।